पञ्चनद्यः सरस्वतीमपियन्ति सस्रोतसः सरस्वती तु पञ्चधाशु एषे भवत्सरिता। ॐ गं गणपतये नमः। ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षात् आत्मासि नित्यं। ऋतं लक्ष्मी, सत्यं लक्ष्मी, अव त्वं माम् अववक्तारम्, अवश्रोतारम्, अवदातारम्, अवधातारम्, अवानूचानमवशिष्यम्, अवपश्चात्तात्, अवपुरस्तात्, अवोत्तरात्तात्, अवदक्षिणात्तात्, अवचोर्ध्वरात्तात्, अवाध्वरात्तात्, सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयः, त्वं चिन्मयः, त्वमानन्दमयः, त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्तस्तिष्ठति, सर्वं जगदिदं त्वयि, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वम् अवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्रोतनित्यं, त्वं शक्तित्यात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा, त्वं विष्णु, त्वं रुद्रास्त्वमिन्द्र, त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरो। गणादीं पूर्वमध्याय, वर्णादीं तदनन्तरम्, अनुस्वारः परतरः, अर्धेन्दुलसितं दारेण रुद्धम्, एतत्तव मनस्वरूपम्। ककारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारशान्तिरूपम्, बिन्दुरुत्तररूपम्, नादसन्धानं सद्भूमिका सन्धिः सैषा गणेशविद्या गणगणिः श्रीकृतगायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे, वक्रतुण्डाय धीमहि, तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं गदं च वरदं हस्तैर्बिभ्राणां मूषकध्वजं, रक्तं लम्बोदरं शूर्पकर्णकं, रक्तवाससं रक्तगन्धानुलिप्ताङ्गम्, रक्तपुष्पैः सुपूजितं, भक्तानुकम्पिनं देवं जगत्कारणमच्युतम्, आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्, एवं ध्यायत्यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये, नमो गणपतये नमः, प्रमदपतये नमस्ते अस्तु। लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः। श्री गणेशाय नमः।